ॐ नमः सोमाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय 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 च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः च नमो नमश्च च नमस्ताम्राय ताम्राय नमश्च च नमस्ताम्राय नमस्ताम्राय ताम्राय नमो नमस्ताम्राय च ताम्राय नमो नमस्ताम्राय च ताम्राय च ताम्राय ताम्राय चारुणाय ताम्राय ताम्राय चारुणाय चारुणाय अरुणाय च चारुणाय च चारुणाय च चारुणाय च अरुणाय च चारुणाय अरुणाय च नमस्तारुणाय अरुणाय च नमः च नमो नमश्च च शङ्गाय नमश्च च नमः शङ्गाय नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय च नमो नमः शङ्गाय च शङ्गाय च शङ्गाय शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय च पशुपतये च पशुपतये पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतये इति पशुपतये च नमो नमश्च च नमो नमः उग्राय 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 नमः उग्राय नमो नमः उग्राय च उग्राय नमो नमः उग्राय च उग्राय चोग्राय उग्राय च भीमाय चोग्राय उग्राय च भीमाय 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 च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमस्ते भीमाय नमो नमश्च च नमो अग्रे वधाय नमश्च च नमो अग्रे वधाय नमो अग्रे वधाय नमो नमो अग्रे वधाय च वधाय नमो नमो अग्रे वधाय च अग्रे वधाय च अग्रे वधाय वधाय च दूरे वधाय दूरे वधाय चाग्रे वधाय वधाय च दूरे वधाय अग्रे वधाय चग्रे च दूरे वधाय दूरे वधाय च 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 दूरे वधाय दूरे वधाय च नमो नमश्च दूरे वधाय च नमः दूरे वधाय दूरे वधाय नमो नमश्च नमो अग्रे अग्रे नमश्च नमो अग्रे नमो हन्त्रे हन्त्रे नमो नमो हन्त्रे च हन्त्रे नमो नमो हन्त्रे च हन्त्रे च हन्त्रे हन्त्रे च हनीयसे हनीयसे च हन्त्रे हन्त्रे च हनीयसे च हनीयसे हनीयसे च हनीयसे च हनीयसे च हनीयसे च हनीयसे च हनीयसे हनीयसे च नमो नमश्च हनीयसे हनीयसे च नमः नमो नमश्च च नमः वृक्षेभ्यो नमश्च च नमो वृक्षेभ्यः नमो वृक्षेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यः वृक्षेभ्यो हरिकेशेभ्यः
केशेभ्यो नमस्काराय हरिकेशेभ्य इति हरिकेशेभ्यः नमस्काराय ताराय नमो नमस्काराय नमो नमस्काराय नमो नमस्काराय नमः ताराय नमो नमस्काराय ताराय शम्भवे नमस्काराय ताराय नमः शम्भवे नमः शम्भवे शम्भवे नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे शम्भवे च मयो भवे च शम्भवे शम्भवे च मयो भवे शम्भवे शम्भवे चमयो भवे च चमयो भवे च चमयो भवे च चमयो भवे च मयो भवे च चमयो भवे मयो भवे च नमो नमश्च मयो भवे च नमः नमः शंकराय शंकराय नमो नमः शंकराय शंकराय नमो नमः शंकराय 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 मयस्कराय मयस्कराय शंकराय शंकराय मयस्कराय समयस्कराय शंकराय समयस्कराय मयस्कराय तमयस्कराय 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 च मयस्कराय तमयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः मयस्करायेति मयः कराय च नमो नमश्च नमः शिवाय शिवाय नमश्च नमः शिवाय नमः शिवाय शिवाय नमो नमः शिवाय शिवाय नमो नमः शिवाय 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 शिवतराय शिवतराय शिवाय शिवाय शिवतराय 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 च नमो नमश्च शिवतराय च नमः शिवतरायेति शिवतराय च नमो नमश्च च नमः हर हर नमः पार्वती पतये हर हर महादेव नाम संकीर्तनं गोविन्द गोविन्द जय जानकी कांत स्मरणं जय राम